वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। जगतः पितरौ वागर्थौ इव सम्पृक्तौ पार्वती परमेश्वरौ नत्वा अद्यतनवर्गस्य प्रारम्भं कुर्मः। कालिदासस्य उक्तिः एषा अस्ति, तपः किलेदं तत् अवाप्ति साधनं मनोरथानाम् अगतिर्न विद्यते। मनोरथानाम् अगतिः न विद्यते, नाम गतिः अस्ति। मनोरथः इच्छा, इच्छायाः पूर्तिः भवत्येव, साध्यमेव, साध्यः। मनोरथः सफलता भवत्येव, किन्तु तदर्थं किम् आवश्यकं? तदनुगुणम् उचितं साधनम् आवश्यकं। साध्यं साधयितुं साधनम् आवश्यकं। तपः इदं तपः तत् अवाप्ति साधनं किल। तपः अवाप्ति साधनम् आवश्यकम्। अस्माकं मनोरथम् इच्छां पूरयितुं तदनुगुणं तदुचितं साधनम् आवश्यकम्। संस्कृतभारत्याः कार्यकर्तारः वयम्। आरम्भकाले अस्माकं मनसि एका इच्छा आसीत्, संस्कृतेन सम्भाषणं करणीयम् इति। किन्तु कथं साध्यं? जनाः संस्कृतेन न वदन्ति किल, कथं साध्यम् इति वयं चिन्तितवन्तः। तदा एकं साधनं प्राप्तं। संस्कृतसम्भाषणशिबिरं नाम एकं साधनं प्राप्तं। संस्कृतसम्भाषणशिबिरसाधनेन इदानीं वयं साधितवन्तः, साध्यं प्राप्तवन्तः, नाम संस्कृतेन सम्भाषणं प्राप्तवन्तः। अतः अस्माकं मनोरथः पूरितः अस्ति। शिबिरगमनम् अनन्तरं निरन्तर अभ्यासः, पठनम् अनन्तरं वयं पाठनं कर्तुम् इच्छामः, तदर्थं प्रशिक्षणवर्गगमनम्, एवं निरन्तरकार्यं, तदेव तपः। एकाग्रबुद्ध्या यदि याम् इच्छां पूरयितुं वयम् इच्छामः, ताम् इच्छां पूरयितुं वयम् एकाग्रतया उद्युक्ताः भवामः, तदा इच्छायाः पूर्तिः साध्यमेव। अतः अस्माकं संस्कृतसम्भाषणं, संस्कृतशिबिरचालनं सर्वं कथं साध्यम् अभवत् इत्युक्ते साधनं वयं प्राप्तवन्तः। संस्कृतभारत्याः पद्धतिद्वारा वयं सम्भाषणसाधनं प्राप्तवन्तः। सम्भाषणशिबिरचालनसामर्थ्यं नाम साधनं प्राप्तवन्तः। अतः इदानीं सर्वेषां मुखतः सहजतया संस्कृतम् आगच्छति। वागीश्वर्याः वागीश्वरस्य प्रसादेन वयं निरन्तरं एतत् कार्यं कुर्मः। इदानीम् अद्यतन अलङ्कारदृष्ट्या उदाहरणं पश्यामः। दिलीपः स्वराज्यस्य परिपालनं कर्तुम् इच्छति। कथं परिपालनं कर्तुम् इच्छति? धर्ममार्गेण परिपालनं कर्तुम् इच्छति। अतः तस्य दृष्टिः, तस्य प्रयत्नः
सर्वं तदनुगुणम् आसीत्। कालिदासः वदति प्रथमं दिलीपस्य आकृतिवर्णनं करोति। यूढोरस्को वृषस्कन्धः सालप्रांशुर्महाभुजः आत्मकर्मक्षमं देहं क्षात्रो धर्मैवाश्रितः। सः क्षत्रियः, क्षत्रियकुले जातः। तस्य आकृतिः कथम् आसीत् इति यदा वदति, क्षत्रियस्य धर्मः एकं स्वरूपं स्वीकरोति चेत् कथं भवति, एवं दिलीपस्य आकृतिः आसीत् इति। अतः क्षात्रो धर्म इवाश्रितः, क्षत्रिय धर्मः यः अस्ति तस्य आचरणं करणीयं, पालनं करणीयम् इति दिलीपस्य संकल्पः, लक्ष्यम्। कालिदासः क्षत्रशब्दस्य, क्षत्रियः इति शब्दस्य अर्थं वदति। क्षत्रस्य शब्दो भुवनेषु रूढः प्रसिद्धः अस्ति। तस्य अर्थः कः? क्षतात् किल त्रायत इति उदग्रः। क्षत्रस्य शब्दो भुवनेषु रूढः। उदग्रः शब्दः अस्ति, अत्यंत उचितः शब्दः अस्ति, अर्थभरितः शब्दः अस्ति क्षत्रिय शब्दः। क्षतात् त्रायते, क्षतात् कष्टात् क्लेशात् जनान् यः रक्षणं करोति सः क्षत्रियः। क्षतात् किल त्रायत इति उदग्रः क्षत्रस्य शब्दो भुवनेषु रूढः। अतः क्षत्रियस्य धर्मः कः? अन्येषां रक्षणं, पशु पक्षिणां रक्षणं, प्रकृतीनां रक्षणं, प्रजानां रक्षणं, तदेव धर्मः इति। धर्मनिरतः दिलीपः स्वराज्यपरिपालनं यदा करोति, तस्य राज्यस्य हिताय सर्वथा चिन्तयति। अतः कालिदासः वदति, कदाचित् शत्रुपक्षे, अतः शत्रुः धार्मिकः अस्ति इति चिन्तयति। यद्यपि शत्रुः, दिलीपस्य शत्रुः अस्ति, किन्तु सः धार्मिकः अस्ति, हितैषी अस्ति। एवमस्ति चेत् सः सम्मतः, तस्य अङ्गीकारं करोति। अस्तु, भवान् शत्रुपक्षे भवतु, तथापि अहं भवतः गुणः अस्ति किल, धर्मः इति धार्मिकगुणः, तेन कारणेन अहं भवन्तम् अङ्गीकरोमि। अन्यः अस्ति स्वकीय बन्धुजनः, किन्तु सः अहितमेव करोति। तादृशः अस्ति तर्हि स्वकीय बन्धुजनमपि सः निराकरोति, परित्यजति। एषः एव गुणः निर्वाहकानाम् अपेक्षितः गुणः। राज्यस्य निर्वहणं करोति दिलीपः। अतः एषः गुणः उत्कृष्टः गुणः अस्ति। यदि एषः गुणः अस्ति तर्हि निर्वहणं साध्यं भवति। निश्चयेन तस्य अपकीर्तिः न भवति, तस्य कीर्तिः एव भवति। एवं वर्णयितुम् इच्छति
अतः एवं श्लोकं वदति कालिदासः। द्वेष्योऽपि सम्मतः शिष्टः तस्यार्थस्य यथौषधम् त्याज्यो दुष्टः प्रियोऽप्यासीत् अंगुलीवोरगक्षता। द्वेष्योऽपि सम्मतः शिष्टः तस्य आर्तस्य यथा औषधम्। त्याज्यः दुष्टः प्रियः अपि आसीत् अंगुली इव उरगक्षता। भगवद्गीतायां धर्म संरक्षणार्थं कार्यद्वयं मया करणीयमिति चिन्तितवान् उक्तवान् अस्ति गीताचार्यः। परित्राणाय साधूनां विनाशाय च दुष्कृता इति। यः धार्मिकः अस्ति तस्य संरक्षणं करणीयम्, यः अधार्मिकः अस्ति तस्य संहारः करणीयः। किन्तु धार्मिकः स्वपक्षे अस्ति वा अथवा शत्रुपक्षे अस्ति वा, अधार्मिकः स्वपक्षे अस्ति वा अथवा अन्यपक्षे अस्ति वा, यद्यपि शत्रुः अस्ति विरोधपक्षे अस्ति किन्तु सः धार्मिकः अस्ति इति चेत् सम्मतः, सः रक्षणीयः। कारणं यदा दिलीपः धर्ममार्गेण एव परिपालनं करोति इति विरोधी शत्रुः चिन्तयति, धार्मिकरीत्या चिन्तयति, स्वकीय वैरीभावं त्यक्त्वा मैत्रीं भजति। यदि दिलीपस्यैव मित्रम् अथवा बन्धुः किन्तु सर्वथा अधार्मिकः अस्ति, तदा दिलीपस्य अपकीर्तिः भवति, तस्य राज्यनिर्वहणे क्लेशः भवति। अतः सः त्याज्यः। शिष्टः सम्मतः, दुष्टः त्याज्यः। एतदेव तस्य मार्गः, धर्ममार्गः दिलीपस्य। तस्य दिलीपस्य सम्मतः, कः सम्मतः? शिष्टः सम्मतः। किन्तु सः कुत्र अस्ति? द्वेष्योऽपि, शत्रुः अस्ति। यद्यपि शत्रुः अस्ति किन्तु सः शिष्टः अस्ति, नाम धार्मिकः अस्ति, धर्मवान् अस्ति, हितचिन्तकः अस्ति, तर्हि सः सम्मतः। अन्यः प्रियः अपि, प्रियोऽपि प्रियः अस्ति, नाम बन्धुः अस्ति अथवा मित्रमस्ति, किन्तु सः कीदृशः अस्ति? दुष्टः, दुष्टः अस्ति। प्रियः किन्तु दुष्टः, स्वभावेन दुष्टः अस्ति। तं सः कीदृशः भवति? त्याज्यः, सः परित्यक्तव्यः। शिष्टः सम्मतः, अङ्गीकर्तव्यः, दुष्टः परित्यक्तव्यः। एतदेव तस्य नीतिः, राजनीतिः अस्ति। राजनीतिम् अवलम्ब्य सः दिलीपः शत्रुमपि स्वपक्षे अङ्गीकरोति, नाम तस्य गौरवं ददाति, कारणं सः शिष्टः अस्ति। स्वकीय बन्धुजनमपि परित्यजति, कारणं सः दुष्टः। इतोपि
स्पष्टम् अवगमयितुं प्रयत्नं करोति कालिदासः। कथम् इत्युक्ते अलङ्कारद्वारा, उपमालङ्कारद्वारा कविः कालिदासः यः विचारः इदानीम् उपस्थापितः तस्य विचारस्य दृढीकरणार्थं प्रतिष्ठापनार्थं काव्यरसिकानां मनसि सम्यक् उद्बोधनार्थम् उदाहरणं ददाति। अस्मिन् श्लोके कालिदासः उपमालङ्कारद्वयम् उपयोगं कृतवान् अस्ति। प्रथमभागे अथवा पूर्वार्धे, श्लोकस्य पूर्वार्धे एकः अलङ्कारः अस्ति, पुनः अन्य उपमालङ्कारः उत्तरार्धे अस्ति। प्रथमभागः नाम पूर्वार्धभागः, द्वेष्यः अपि सम्मतः शिष्टः तस्य दिलीपस्य शिष्टः सम्मतः, द्वेष्यः अपि शिष्टः सम्मतः। कथमिव? आर्तस्य औषधम् इव। आर्तः नाम रोगपीडितः इत्यर्थः। एकः रोगपीडितः अस्ति, रुग्णः अस्ति, तस्य रोगनिवारणार्थं किं करोति? सः औषधं स्वीकरोति। औषधे रुचिः अस्ति। अभिमतरुचिः न भवेत् अपि। या रुचिः अस्ति सा रुचिः मह्यं न रोचते। उदाहरणार्थं तिक्तरुचिः अस्ति। इदानीं कोरोना निमित्तम् आयुर्वेदज्ञाः वदन्ति औषधं स्वीकुर्वन्तु इति, एवं सिद्धवैद्याः अपि वदन्ति कफज्वर जलं पानजलं यदि पिबामः तिक्तरुचिः अस्ति, मम इष्टरुचिः न, सा रुचिः इष्टा न, तथापि मम आरोग्यनिमित्तं मम हिताय अहं किं करोमि? औषधं स्वीकरोमि। यद्यपि रुचिः इष्टा नास्ति, तथापि औषधं वयं स्वीकुर्मः। कारणं किम्? औषधे एकः गुणः अस्ति, रोगनिवारण शक्तिः अस्ति। रोगनिवारणशक्तिः औषधे अस्ति, अतः औषधं वयं स्वीकुर्मः। औषधं सम्मतं। यथा आर्तस्य रोगपीडितस्य औषधं सम्मतं, तथा दिलीपस्य द्वेष्यः शिष्टः द्वेष्यः सम्मतः। अत्र दिलीपस्य विषये वदति, अतः दिलीपः एव उपमेयम् अस्ति। तस्य द्वेष्यः अपि शिष्टः सम्मतः। तस्य शत्रुः एव, किन्तु सः शिष्टः अस्ति, अतः सः सम्मतः। इदानीं
दिलीपस्य शत्रुः शिष्टः अस्ति सम्मतः, शिष्टः सम्मतः नाम सः अङ्गीकरोति, तस्य गौरवं ददाति। कथमिव? आर्तस्य औषधम् इव। दिलीपस्य शिष्टः सम्मतः, आर्तस्य औषधं सम्मतम्। दिलीपः उपमेयम्, आर्तः उपमानम्। उपमेय संबंधः विषयः कः? दिलीपस्य शिष्टः सम्मतः। उपमानस्य संबंधः विषयः कः? आर्तस्य औषधं सम्मतम्। शिष्टः अंगीकारयोग्यः, औषधम् अंगीकारयोग्यम् अस्ति। शिष्ट इति शब्देन एव तस्य धार्मिकादि गुणः ज्ञायते। औषधम् इति शब्देन एव रोगनिवारणशक्तिः तत्र विद्यते इति ज्ञायते। किन्तु तत्र इतोपि एकः विशेषः अस्ति। सः शिष्टः कीदृशः अस्ति, कुत्र अस्ति? सः शत्रुः अस्ति, द्वेष्योऽपि। किन्तु उपमाने तदनुगुणशब्दः साक्षात् न प्रयुक्तः, तथापि वयम् ऊहां कर्तुं शक्नुमः। औषधं सर्वदा कथं भवति? अस्माकं या रुचिः इष्टा अस्ति सा एव रुचिः औषधे भवति इति न। सामान्यतया तिक्तरुचिः भवति। अतः एव सामान्यम् आयुर्वेद वैद्याः किं कुर्वन्ति? कृत्वा किञ्चित् आवश्यकं चेत् मधु योजयतु इति वदन्ति। अतः अस्माकम् अभिरुचिम् अनुसृत्य औषधस्य रुचिः न भवति। यद्यपि अभिरुच्यनुगुणं नास्ति औषधस्य रुचिः, तथापि सम्मतम् इति। द्वेष्योऽपि दुष्ट इति यः शब्दः उक्तः, तस्य शब्दस्य साक्षात् शब्दः यद्यपि न प्रयुक्तः, किन्तु औषधस्य गुणद्वारा वयं ज्ञातुं शक्नुमः। अतः अत्र उपमालङ्कारः अस्ति। दिलीपः उपमेयमस्ति, आर्तः उपमानमस्ति, सम्मतत्वं सादृश्यमस्ति। यथा इति शब्दः अस्ति उपमावाचकशब्दः। इदानीं प्रथमभागे एकः उपमालङ्कारः प्रयुक्तः। द्वितीयभागे श्लोकस्य अपरार्धे पुनः उपमालङ्कारस्य प्रयोगः उक्तः अस्ति। त्याज्यः दुष्टः प्रियः अपि। यद्यपि प्रियः अस्ति, किन्तु सः दुष्टः अस्ति। सः त्याज्यः। दिलीपस्य दृष्ट्या प्रियः अपि त्याज्यः एव। कदा? यदि सः दुष्टः भवति। दुष्टः प्रियः त्याज्यः, शिष्टः शत्रुः सम्मतः। कथमिव इति यदा उदाहरणं वदति, त्याज्यो दुष्टः प्रियः अपि। कथमिव? अंगुलीवोरगक्षता, अंगुली इव उरगक्षता। अंगुली
पादाङ्गुलिः इति चिन्तयतु। यदा कृषकाः कर्मकराः वयं सर्वे ग्रामेषु कृषिक्षेत्रेषु यदा गच्छामः तत्र सर्पाः भवन्त्येव। सामान्यम् अस्माकं शब्दं श्रुत्वा ते गच्छन्ति, अज्ञात्वा कदाचित् किं कुर्वन्ति, तत्र अस्मान् पीडयन्ति, नाम दशति सर्पः। यदा सर्पेण पीडितः दष्टः तस्य वैद्ये कथं चिकित्सा भवति? इदानीम् औषधं यच्छन्ति, तत् पूर्वं झटिति करणीयम् एकं कार्यमस्ति। तत्र यत्र बाधा जाता झटिति तस्य भागस्य बन्धनं कुर्वन्ति, अनन्तरं विष निवारणार्थम् औषधं यच्छन्ति। किन्तु विषस्य वेगः अधिकः भवति चेत् तस्य भागस्य कर्तनं करणीयं, तदा एव जीवनस्य संरक्षणं भवति। नो चेत् ओ भागः गच्छति किल, मम एव शरीरस्य भागः किल इति यदा चिन्तयामः सम्पूर्णदेहः गच्छति, जीवनं गच्छत्येव। जीवनसंरक्षणार्थम् अङ्गुल्याः त्यागं वयं कुर्मः। कारणं किम्? अङ्गुली मध्ये दोषः अस्ति, विषः अस्ति, सर्पविषः अस्ति। सर्पविषयुक्ता अस्ति अङ्गुली। अतः जीवनस्य संरक्षणार्थम् अङ्गुलीं वयं त्यजामः, परित्यजामः। एवमेव दिलीपः दुष्टं परित्यजति। आर्तस्य अंगुली उरगक्षता अंगुली त्याज्य। आर्तः नाम अत्र सर्पेण पीडितः, सर्प उरगक्षता, उरगः नाम सर्पः, उरसा गच्छति इति उरगः सर्पः। सर्पः दंशनं कृतवान्, तर्हि तस्य मनुष्यस्य संरक्षणं कथम् इति चेत् तस्य विषयुक्तभागस्य झटिति निष्कासनं किल। एवमेव राज्यस्य संरक्षणं करणीयम्, अपकीर्तिं विना राज्यपरिपालनं करणीयं चेत् यद्यपि प्रियः अस्ति, बन्धुजनः अस्ति, मित्रमस्ति, किन्तु दुष्टः अस्ति, तर्हि सः त्याज्यः, सः त्यक्तव्यः, परित्यक्तव्यः। इदानीं अर्थस्य अंगुली उरगक्षता अंगुली, उरगक्षता इति कारणेन उरगक्षता इति विशेषणम्। अंगुली कीदृशी अंगुली? उरगक्षता अंगुली। अंगुली कुत्र अस्ति? अस्माकं शरीरे एव अस्ति, अन्यस्य न, अस्माकमेव शरीरे अस्ति। अस्माकं शरीरे विद्यमानम् एकम् अङ्गम् इति मत्वा विषयुक्तं शरीरं वयं एवमेव संरक्षणं कुर्मः, तथा संपूर्ण देहे विषः गच्छति, प्रसरति, तथा जीवः गच्छति एव। अतः आर्तस्य लक्ष्यं किं भवति? तस्य जीवनस्य संरक्षणं। तदर्थं सः किं करोति? यद्यपि मम शरीरस्य अंगुली तस्य कर्तनं करोमि इति
यथा कर्तयति तदा यद्यपि स्वकीय बन्धुः अस्ति किन्तु सः दुष्टः अस्ति अतः तस्य त्यागं करोति दिलीपः। दिलीपः पूर्वम् उक्तवन्तः वयं दृष्टवन्तः दिलीपविषये एव वदति अतः सः एव उपमेयम् आर्तस्य उपमानम् अत्र अङ्गुली इति अस्ति दुष्टः इति शब्दस्य आर्तस्य अङ्गुली कीदृशी अङ्गुली अस्ति उरगक्षता अङ्गुली सा दुष्टशब्देन किं ज्ञायते तस्य दुस्वभावः अस्ति सर्वथा अहितमेव करोति विपरीतमेव करोति अधार्मिकः सः अतः अधर्ममार्गमेव आश्रयणं करोति अधर्ममार्गस्य आश्रयणं करोति अतः सः दुष्टः। उरगक्षता अङ्गुली सर्पदष्टः अस्ति दष्टा अस्ति अतः तत्र विषभरितं भवति अतः विषयुक्तम् अस्ति विषयुक्ता अङ्गुली अतः सा त्याज्या। यथा विषयुक्ता अङ्गुली त्याज्या अथवा आर्तस्य विषयुक्ता अङ्गुली त्याज्या अस्ति तथा दिलीपस्य प्रियः दुष्टः प्रियः त्याज्यः। एवम् अत्रापि उपमालङ्कारस्य प्रयोगं कृतवान् अस्ति कालिदासः। एकस्मिन् एव श्लोके उपमालङ्कारद्वयम् उचितरूपेण कालिदासः प्रयोगं कृतवान्। एवं कालिदासस्य सामर्थ्यं वयम् अवगच्छामः। इतोपि अन्य एकम् उदाहरणं पश्यामः। तत्र उपमालङ्कारः अस्ति एतावत्पर्यन्तम् उपमेयम् एकम् अस्ति अनन्तरं तदनुगुणम् उपमानम् अस्ति एकम् उपमानम् अस्ति एवमेव दृष्टवन्तः। इदानीम् अग्रिमश्लोके वयं पश्यामः उपमेयम् एकमेव किन्तु उपमानत्रयम्। उपमेयम् एकं किन्तु उदाहरणरूपेण उपमानत्रयं दत्तवान् अस्ति। एकम् उपमेयं तदनुगुणम् एकम् उपमानम् इति चेत् उपमालङ्कारः इति वदामः। अत्रापि उपमालङ्कारः एव उपमेयम् एकं किन्तु उपमानम् एकं न अनेकं। तदा तत्र उपमा इति वदामः किल तत्र किञ्चित् नाम परिवर्तनमस्ति मालोपमा इति वदामः। एकमेव पुष्पमस्ति चेत् माला इति वदामः वा न अनेकं पुष्पं यदा भवति माला इति वदामः। मिलित्वा यदा वदामः एकत्र योजयित्वा पुष्पाणि योजयित्वा कुर्मः तदा माला इति वदामः। अथवा एकस्मिन् एव श्लोके उपमान अनेकम् उपमानं करोति एकस्य उपमेयस्य अनेकम् उपमानं करोति तत्र मालोपमा इति अलङ्कारः। उपमालङ्कारः एव किन्तु तत्र किञ्चित् मात्रेण भेदः अस्ति। एकम् उदाहरणं न अनेकम् उदाहरणम् अतः मालोपमा इति। कः श्लोकः? एषः श्लोकः कुमारसम्भवे अस्ति। प्रभामहत्या शिख एव दीपः त्रिमार्ग एव त्रिदिवस्य मार्गः संस्कारवत्या गिरामनीषी तया सपूतश्च विभूषितश्च।
सन्दर्भः पार्वत्याः जननम्। पार्वत्याः पिता हिमवान्, माता मेना। यदा पार्वत्याः जननम् अभवत्, हिमालय पर्वतस्य देवतात्मा सह तस्य पुत्री रूपेण साक्षात् देवी आगतवती। तस्याः देव्याः जननम् अभवत्। तदा तस्य महान् सन्तोषः। तस्मिन् सन्दर्भे एवं कालिदासः वर्णयति। तया सह पूतः विभूषितः च। अत्र तया नाम पार्वत्या इत्यर्थः। सः नाम सन्दर्भे हिमवान् इत्यर्थः। सः हिमवान् पूतः पवित्रः जातः, विभूषितः शोभायुक्तः जातः। सः पूतः विभूषितः च। तस्य कारणं किं? तया पार्वत्या जनन कारणेन पुत्री रूपेण जनिता सा। तेन कारणेन पिता हिमवान्, पूतः पवित्रीकृतः, अनन्तरं विभूषितः च। तस्य मुखशोभा अत्यधिका जाता। एवं हिमवतः विषये कालिदासः श्लोकस्य अन्तिमपादे उक्तवान्। तया स पूतश्च विभूषितश्च इति। इदानीं हिमवान् एव उपमेयम्। तर्हि उपमानरूपेण किं किं वदति? सः हिमवान् पूतः विभूषितः। कारणं तया पार्वत्या हिमवान् पूतः विभूषितः च। तर्हि उपमानरूपेण सः वदति। कारणं केवलं पूतः विभूषितः इति वदामः, सामान्यवार्ता इव भवति। पत्रिकासु एका वार्ता अस्ति चेत् एवमेव, किन्तु कवित्वं न भवति। अतः तत्र कालिदासः अनेकम् उदाहरणं ददाति। इदानीं दीपः अस्ति। वर्तिकायाः अग्रिमभागे किञ्चित् अग्निः अस्ति, किञ्चित् मात्रेण अग्निः अस्ति। शोभते वा? न शोभते। अतः वयं किं कुर्मः? किञ्चित् यथा शिखा ज्वाला अधिका भवति एवं तस्य वर्धनं कुर्मः। दीपः शिखया शोभते किल? अनन्तरं यदा दीपः भवति, दीपप्रज्वालनेन एव तत् स्थानं पवित्रं भवति, मङ्गलकरं भवति तत् स्थानं। दीपो अपहरति पापम्, दीपो हरति पापानि। सर्वविध पापं दीपः अपहरति। कारणं दीपशक्तिः ज्वालाशक्तिः। अतः दीपः पूतः इदानीं पवित्रीकृतः।
विभूषितः यदा सम्यक् ज्वलति तस्य शोभा अपि अधिकः भवति शोभा अधिका भवति केन कारणेन दीपः पूतः विभूषितः शिखया ज्वालया ज्वाला कथमस्ति अत्यन्त कान्तियुक्ता अस्ति प्रभा महत्या महत्वपूर्णा अस्ति प्रभा महत्या विशिष्ट प्रकाशः अस्ति विशिष्ट प्रकाशयुक्तया शिखया दीपः पूतः विभूषितश्च दीपस्य प्रज्वालनेन अंधकारः गच्छति अतः यत्र दीपः अस्ति तत्र पवित्रता भवति अनन्तरं पूर्वम् अंधकारः सम्यक् यदा दीपः ज्वलति तदा संपूर्ण प्रकाशयुक्तः भवति तत् स्थानं प्रकाशयुक्तं भवति तत् स्थानम् अतः तत् स्थानं शोभते एव अतः दीपः अपि शोभां प्राप्नोति दीपः पूतः विभूषितः च इदानीं दीपः इति एकम् उदाहरणम् प्रभा महत्या शिखया अत्यंत प्रकाशयुक्तेन ज्वालेन दीपः पूतः विभूषितश्च एकम् उदाहरणम् अत्र उपमानं दीपः दीपः पूतः विभूषितश्च पूतः विभूषितः इति सादृश्यम् द्वितीयम् उदाहरणं वदति त्रिमार्गया इव त्रिदिवस्य मार्गः स्वर्गमार्गः स्वर्गमार्गः पूतः विभूषितश्च पवित्रीकृतः शोभां प्राप्नोति च कथं मार्गः पूतः विभूषितश्च द्वितीयम् उदाहरणं मार्गः उपमानं मार्गः मार्गः कस्य मार्गः देवमार्गः अथवा स्वर्गमार्गः आकाशः इत्यर्थः आकाशमार्गः पवित्रीकृतः कथं कया पवित्रीकृतः तत्र गङ्गायाः प्रवाहः अस्ति आकाशगंगा इति वदामः किल त्रिमार्गया त्रिमार्गा पूर्वं ब्रह्मलोके आसीत् अनन्तरं भूलोकम् आगच्छति अनन्तरं पाताललोकम् आगच्छति स्वर्गलोके अस्ति प्रथमं भगीरथस्य प्रार्थना कारणेन सा भूलोकम् आगत्य पुनः पाताललोकपर्यन्तं गतवती अतः त्रिमार्गा इति गङ्गायाः नाम स्वर्गस्य मार्गः पवित्रीकृतः केन कारणेन गङ्गायाः प्रवाहकारणेन गङ्गायाः प्रवाहकारणेन अतः ये तत्र गच्छन्ति तेषां पापः अपि गच्छति गङ्गायाः नाम उच्चारणेन एव पापं गच्छति इत्यपि गंगा गंगेति यो ब्रूयात् योजनानां शतैरपि मुच्यते सर्वपापेभ्यः विष्णुलोकं स गच्छति इति एकः श्लोकः अस्ति। गंगा गंगा इति नाम उच्चारणं करोति पर्याप्तं, सः पवित्रीकृतः भवति। यदि गंगायाः प्रवाहे
गंगायाः प्रवाही तिष्ठति संचरति तदा वक्तव्यं वा? अतः मार्गे गंगायाः प्रवाहः अस्ति स्वर्गमार्गे, अतः मार्गः पवित्रीकृतः। अनन्तरं तस्याः सौन्दर्यं यदा पश्यामः तेन कारणेन मार्गस्य स्वर्गमार्गे यदा सा प्रवहति मार्गः अपि सुशोभितः भवति, शोभायुक्तः भवति मार्गः। अतः विभूषितश्च। प्रथमम् उदाहरणं दीपः, दीपः पूतः विभूषितश्च। द्वितीयम् उदाहरणं मार्गः, मार्गः पूतः विभूषितश्च। तृतीयम् उदाहरणमस्ति संस्कारवत्या इव, संस्कारवत्या इव गिरामणीषि, संस्कारवत्येव गिरामणीषि। मनीषी विद्वान्, विद्वज्जनानां गौरवं कुत्र भवति, कथं भवति? तस्य वाचा, वाग्व्यवहारेण, वाचामेव प्रसादेन लोकयात्रा प्रवर्तते। वाक् अस्ति किल, तद् बहु मुख्यमस्ति। वाग्भूषणं भूषणम् इति वदामः। अतः उचितः अत्यन्त उत्तमम् अलङ्कारवस्तु इति पश्यामः वाक्येव। वाग्भूषणं भूषणम्। अन्यभूषणानि तात्कालिकरूपेण, किन्तु पूर्णतया न। यद्यपि तादृश भूषणानि न सन्ति, यदि वाग्भूषणमस्ति पर्याप्तं, सर्वत्र अस्माकं जयः भवति। वाग्भूषणं भूषणम्। अनन्तरं यदि सा वाक् अत्यन्त परिष्कृता वाक् भवति तदा परिष्कृत वाक् प्रयोगेन यः प्रयोगं करोति तस्य गौरवं भवति। विद्वान् इति सर्वे अङ्गीकुर्वन्ति। मनीषी पूतः विभूषितश्च। विद्वान् पूतः विभूषितश्च। कथं विद्वान् पूतः अनन्तरं विभूषितः भवति चेत् गिरा स्ववाचा। कथं विद्वज्जनः संभाषणं करोति, भाषते, शास्त्रानुगुणं, विषयः अपि शास्त्रानुगुणं भवति, भाषा प्रयोगः अपि शास्त्रानुगुणं भवति। शास्त्रेण परिष्कृता वाक् भवति, तस्य वाक्, तस्य भाषणं परिष्कृतं भाषणं। संस्कारवत्या, संस्कारः नाम इदानीं व्याकरणशास्त्र अस्ति, तत्र एषः प्रयोगः एवं करणीयः, एवं न करणीयः, साधुप्रयोगः असाधुप्रयोगः, एवं भाषायाः शुद्धिविषये व्याकरणशास्त्रे वयं पठामः। एवं एकं एकं शास्त्रमपि कथं वक्तव्यं कथं न वक्तव्यं, कथं प्रयोगः करणीयः कथं न करणीयः एवम्। अतः विद्वज्जनः किं करोति, तद् तस्य ज्ञानं प्राप्य, भाषाज्ञानं शास्त्रज्ञानं प्राप्य तदनुगुणं प्रयोगं करोति। अतः संस्कारवती अस्ति भाषा। संस्कारवत्या गिरा, परिष्कृता, शास्त्रेण परिष्कृता वाक्,
यदि तया वाचा व्यवहारं करोति विद्वान् तदा तस्य गौरवं भवति, सम्माननं भवति। सः पूतः विभूषितः च भवति। संस्कारवत्या गिरा मनीषी, मनीषी इव, मनीषी अत्र उपमानं, तृतीयम् उपमानं। कथं मनीषी पूतः विभूषितः च भवति? संस्कारवत्या गिरा इति। वयं सर्वे भाषां पठामः, संस्कृतभाषां पठामः। भाषायाम् एव अस्ति संस्कृतम् इति। अतः संस्कारयुक्त भाषाप्रयोगः करणीयः। तर्हि भाषा सुष्ठु ज्ञातव्या अस्ति। केवलं जानीमः प्रयोजनं न, तस्य प्रयोगः करणीयः। अस्माकं संस्कृतभारत्याः एकं पुस्तकमस्ति, ज्ञानी धर्मः उत प्रयोगे इति। केवलम् अहं जानामि इति चेत् प्रयोजनं न, यत् जानामि तस्य प्रयोगं करोमि इति। अतः संस्कारवत्या गिरा मनीषी पूतः विभूषितः च इति यत् उदाहरणं दत्तं। कदाचित् अग्रे संस्कृतभारत्याः कार्यकर्तारः संस्कृतं पठिष्यन्ति, तेषाम् उपयोगाय मार्गदर्शनार्थं भवेत् इति मत्वा कालिदासः दत्तवान् स्यात् एतम् उदाहरणम्। एका उक्तिः अस्ति, एकः शब्दः सम्यक् ज्ञातः सुष्ठु प्रयुक्तः स्वर्गे लोके कामधुक् भवति इति। एकः शब्दः सम्यक् ज्ञातव्यः, तस्य स्वरूपं किं, मूलशब्दः कः, कथं तादृशरूपम् आगच्छति, नामपदं वा क्रियापदं वा, प्रत्ययः कः, कथं तस्य अर्थभेदः भवति, कुत्र तस्य समानार्थः भवति, तस्य प्रयोगः कीदृशः भवति, एतादृशविचारः अस्माभिः करणीयः। यदि एकं शब्दं सम्यक् वयं जानीमः, ज्ञात्वा तदनुगुणं शास्त्रानुगुणं वयं प्रयोगं कुर्मः, तदा अस्माकं मनसि अत्यन्त आनन्दः भवति। यत् इच्छामः तत् मिलति एव। अस्माकं सर्वेषाम् इच्छा का? अस्माकम् आत्मतृप्तिः, सन्तोषः अस्माकं शिबिरचालनेन वयं प्राप्नुमः एव, संस्कृतपाठनेन वयं प्राप्नुमः एव। अतः अस्माकम् इच्छापूर्तिः भवति। अन्य इच्छा अपि अस्ति। का? संस्कृतेन सर्वे जनाः व्यवहारं कुर्युः। केवलं देवभाषा इति वयं प्रशंसां न कुर्मः। प्रशंसा अस्त्येव, प्रतिष्ठिता अस्ति, किन्तु सा भाषा जनभाषा भवेत् इति संस्कृतभारत्याः सङ्कल्पः। सङ्कल्पं सार्थकं कर्तुम् इच्छामः, तर्हि व्यवहारः करणीयः। अतः अस्माकं भाषा परिष्कृता भाषा भवेत्। अतः एव इदानीं संस्कृतभारती द्वारा भाषाशुद्धिनिमित्तं शुद्धिकौमुदी इति ग्रन्थस्य प्रकाशः कृतः अस्ति। इदानीं डॉक्टर विश्वास महोदयः तस्य पाठनमपि कुर्वन् अस्ति। भवन्तः पश्यन्ति इति मन्ये, यूट्यूब मध्ये पाठः प्रचलति। तद्वारा अस्माकं भाषाशुद्धिः भवति। अतः संस्कारवत्या गिरा परिष्कृतवाचा मनीषी विद्वान् पूतः
विभूषितः। अतः यदि शुद्धभाषया व्यवहारं कुर्मः तदा वयं पवित्रीकृताः भवामः। अनन्तरम् अस्माकं गौरवं, विभूषणं नाम अत्र गौरवं। जनाः, अन्ये जनाः, सामान्यं वयं पश्यामः, एक शिबिरं चालयामः चेत् सर्वे सन्तुष्टाः भवन्ति। समारोपदिने भवान् साक्षात् आदिशङ्कराचार्यः अथवा सरस्वती देवी इत्यादिकं प्रशंसां कुर्वन्ति। तत्सर्वं बहु मस्तकेन स्थापयामः, किन्तु गौरवं यच्छन्ति। कारणं किं? केवलम् अस्माकं वेशभूषणं दृष्ट्वा गौरवं न यच्छन्ति, अस्माकं मुखतः संस्कृतम् आगच्छति। वयं संस्कृतेन व्यवहारं कुर्मः, ये आगच्छन्ति तान् तादृशमार्गे नयामः। तदर्थम् अतः वयं संस्कारवत्या गिरा पूताः भवामः, विभूषिताः च भवामः। एवम् उपमेयम् एकमेव, किन्तु तत्र उपमानत्रयं दत्तवान् अस्ति। अतः अत्र मालोपमा इति अलङ्कारः विद्यते। संस्कारः इति वदामः, शिष्टैः यदुक्तम् एतत् आचरणीयं न आचरणीयम् इति यदुक्तं तदनुसृत्य वयं गच्छामः, तदेव अस्माकं संस्कृतिः भवति। सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यमप्रियं, प्रियं च नानृतं ब्रूयात् एष धर्मः सनातनः इति प्रसिद्धं सुभाषितम् अस्ति। वयं श्रुतवन्तः, पठितवन्तः स्युः। अस्माभिः सत्यं वक्तव्यम्, एवम् असत्यं न वक्तव्यं। केवलं पठामः पर्याप्तं न, जीवने आचरणं कुर्मः, तदा एव संस्कारः भवति, संस्कृतिः भवति। अतः वयं सर्वे यथा कालिदासः उक्तवान् तदनुगुणं संस्कारयुक्त भाषाप्रयोगं कुर्मः, जीवनं कुर्मः, तदा वयं सर्वे पूताः च भवामः इत्युक्त्वा एवं कालिदासः उपमालङ्कारस्य उपयोगं प्रयोगं विभिन्नेषु सन्दर्भेषु करोति, किन्तु एकैकत्रापि तस्य शोभा, तस्य सौन्दर्यम् अत्यधिकम् अस्ति इति वयम् अवगच्छामः। एवम् अग्रेपि अन्यानि उदाहरणानि पश्यामः। पुनर्मिलामः। धन्यवादः।